हरिः ॐ ॐ श्री गुरुभ्यो नमः हरिः ॐ नमः सर्वेभ्यः सर्वेषां हार्दं स्वागतम् आदौ प्रार्थनां कुर्मः अजन्निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णं परन्निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो ज्ञानं देहि स्मृतिं देहि विद्यां देहि सरस्वती प्रतिष्ठां कवितां देहि शक्तिं शिष्य प्रबोधिकां वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः धन्यवादः सर्वेभ्यः अथ वयं दशमः श्लोकं स्वीकुर्मः इदानीं श्लोकः एवमस्ति योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः इदानीम् अत्र रहसि महाप्राणमपि द्वित्वमपि द्वयमपि अस्ति अत्र किमपि नास्ति अग्रे अन्य इदानीं पदच्छेदः एवम् अस्ति अत्र योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा निराशीः अपरिग्रहः इत्येव अस्ति अनन्तरम् अन्वयम् एवम् अस्ति अत्र यतचित्तात्मा निराशीः अपरिग्रहः एकाकी योगी अत्र सर्वं विशेषणमस्ति अत्र यतचित्तात्मा निराशीः अपरिग्रहः एकाकी योगी रहसि स्थितः सततम् आत्मानं युञ्जीत इत्येव अन्वयं भवति अत्र पदार्थः यतचित्तात्मा इत्युक्ते अत्र नियन्त मनोदेहः इति भवति निराशीः अपगततृष्णः इति अपरिग्रहः इत्युक्ते अत्र परिग्रहरहितः इति एकाकी इत्युक्ते अत्र सहायरहितः अथवा एकांगी इत्येव अपि भवति योगी एव रहसि विजने स्थितः वर्तमानः सततं सदा आत्मानं मनः युञ्जीत योजयेत् अत्र समाधिमग्नं कुर्यात् इत्येव भवति तात्पर्यम् एवमस्ति अत्र योगी जनान्तरेण रहितः योगी अत्र जनान्तरेण रहित इत्युक्ते जननिबिडः प्रदेशः अत्र इति वशीकृतचित्तः तृष्णाविहीनः परिग्रहशून्यः च सन् निर्जनप्रदेशे स्थित्वा मनः सततम् आत्मविषयकं कुर्यात् इत्येव अनन्तरम् अत्र योगी ध्यायी अत्र युञ्जीत समादध्यात् सततं सर्वदा आत्मानम् अत्र अन्तःकरणं रहसि एकान्ते गिरिगुहादौ स्थितः सन् एकाकी असहायः इत्येव भवति अनन्तरं रहसि स्थितः एकाकी च इति विशेषणात् तत्र सन्न्यासं कृत्वा इति अर्थः भवति यतचित्तात्मा इत्युक्ते चित्तम् अन्तःकरणम् आत्मा देहश्च संयतौ यस्य सः इति यतचित्तात्मा इत्येव निराशीः अथ वीततृष्णः अपरिग्रहः इत्युक्ते अत्र परिग्रहरहितः च इति अर्थः सन्न्यासिः ते अपि
त्यक्त सर्वपरिग्रहः सन् युञ्जीत इति अर्थः भवति। अतः इदानीं योगं युञ्जतः आसन आहार विहारादीनां योगसाधनत्वेन नियमः व्यक्तव्यः। प्राप्तयोगस्य लक्षणं तत्फलादि च इत्यतः आरभ्यते अत्र। तत्र आसनमेव तावत् प्रथमम् उच्यते इत्येव अत्र। अनन्तरम् अग्रिमश्लोके तद् भवति। इदानीं योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः। श्रीलता भगिनी। राम राम बहिनी। योगी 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 युञ्जीत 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 सततम् सततं सततम् आत्मानं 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 रहसि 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 स्थितः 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 एकाकी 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 यतचित्तात्मा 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 निराशीः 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 अपरिग्रहः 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 योगी युञ्जीत योगी युञ्जीत योगी युञ्जीत सततं सततं सततम् आत्मानं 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 रहसि स्थितः रहसि स्थितः रहसि स्थितः एकाकी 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 यतचित्तात्मा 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 निराशीरपरिग्रहः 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 योगी युञ्जीत सततम् योगी युञ्जीत सततम् योगी युञ्जीत सततम् आत्मानं रहसि स्थितः आत्मानं रहसि स्थितः आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा एकाकीयत चित्तात्मा एकाकीयत चित्तात्मा निराशीरपरिग्रहः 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 योगी युञ्जीत सततम् योगी युञ्जीत सततम् योगी युञ्जीत सततम् आत्मानं रहसि स्थितः आत्मानं रहसि स्थितः आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा एकाकीयत चित्तात्मा एकाकीयत चित्तात्मा निराशीरपरिग्रहः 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 योगी युञ्जीत सततम् आत्मानं रहसि स्थितः योगी युञ्जीत सततम् आत्मानं रहसि स्थितः योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा निराशीरपरिग्रहः एकाकीयत चित्तात्मा निराशीरपरिग्रहः एकाकीयत चित्तात्मा निराशीरपरिग्रहः योगी युञ्जीत सततम् आत्मानं रहसि स्थितः
एकाकीयत चित्तात्मा निराशीरपरिग्रहः योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः सौम्य चिदानंद भगिनी योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः श्रीदेवी मेहता भगिनी योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः सुमति वेंकटेशन भगिनी योगी युज्जित सिददम् आत्मानं रगसिदः एकाकीयद सिद्धात्मा निराचीर परिग्रहः योगी युज्जित युञ्ज योगी युज्जित युज् नास्ति सदम् युञ्जीत ओके योगी युज्जीद सददम् युज्जीत नास्ति युञ्जी अत्र यु- ञकार अपि अस्ति किल युञ्जीद ओके आ, योगी युञ्जीद सददम् आत्मानं रहसिद्धिदः रहसि एकाकी स्थितः रहसिद्धिदः एकाकी यदसिद्धात्मा निराचीर परिग्रहः न निराशीरपरिग्रहः निराशीर परिग्रहः प्राक्टिस् करोतु अग्रिमश्लोकः द्वयम् अपि मिलित्वा अस्ति अत्र पश्यामः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं चैलाजिनकुशोत्तरम् शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं चैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये अत्र ष्ठा महाप्राणं स्थि महाप्राणं नात्युच्छ्रि अत्र एतत् रेप एतदपि वक्तव्य च्रा इति वदति किल तदपि एतदपि अत्र लेखितुं शक्यते नात्युच्छ्रि छ्रि इति वक्तव्यम् एतत् नात्युच्छ्रितम् अत्र अनुस्वार नकार अस्ति अतः न भवति अत्र मनः कृत्वा जिह्वामूले अस्ति शुद्ध महाप्राणमस्ति किमपि अत्र नास्ति अस्तु इदानीं पदच्छेदः शुचौ देशे प्रतिष्ठाप्य स्थिरम् आसनम् आत्मनः न अत्युच्छ्रितं न अतिनीचं चैलाजिन कुशोत्तरम् एतत् समस्तपदमस्ति अनन्तरं द्वितीयमस्ति तत्र एकाग्रं मनः कृत्वा अत्र समस्तपदं यतचित्तेन्द्रियक्रियः अत्र द्वित्वा भवति यक्रियः इति अनन्तरम् उपविश्य आसने युञ्ज्यात् योगं
आत्मविशुद्धये इत्येव भवति। अनन्तरम् अन्वयः मिलित्वा अस्ति। यतचित्तेन्द्रियक्रियः शुचौ देशे स्थिरं नात्युच्छ्रितं नातिनीचं चैलाजिनकुशोत्तरम् आत्मनः आसनं प्रतिष्ठाप्य तत्र आसने उपविश्य मनः एकाग्रं कृत्वा आत्मविशुद्धये योगं युञ्जात् एवमेव अस्ति। अनन्तरं पदार्थः अयमस्ति अत्र। अत्र यतचित्तेन्द्रियक्रियः इत्युक्ते अत्र नियतेन्द्रियव्यापारः इति भवति। अनन्तरं शुचौ इत्युक्ते अत्र परिशुद्धे इति, देशे स्थाने इत्येव, स्थिरम् अचलं, नात्युच्छ्रितम् इत्युक्ते अत्र नात्युन्नतं, नाति उन्नतम् इति भवति, नात्युन्नतम् इति अत्र सन्धिमस्ति, नातिनीचं, नाति निम्नम् इति भवति, चैलाजिनकुशोत्तरम् इत्युक्ते अत्र चैलाजिनकुश उत्तरं तदेव भवति अत्र, वस्त्रकृष्णाजिन दर्भोत्तरम् इत्येव अर्थं भवति। चैलाजिनकुश, कुश इत्युक्ते दर्भे, दर्भा इति, वस्त्र चैलाजिन, कृष्णजिन जानाति किल, कृष्णचर्म त्वक् इति, कृष्ण किमस्ति प्राणी, कृष्ण किमपि न जाने, तदेव मृग, सारी कृष्णमृगस्य त्वक् तदेव कृष्णाजिन इति भवति। योगी तत् उपरि एव तिष्ठति इत्येव। अनन्तरम् आत्मनः, अत्र स्वस्य आसनं इत्युक्ते पीठम् इति, प्रतिष्ठाप्य संस्थाप्य तत्र तस्मिन् आसने पीठे उपविश्य, तद् उपविश्य एव मनः चित्तम् एकाग्रम् अत्र संलग्नं कृत्वा विधाय आत्मविशुद्धये अंतःकरण नैर्मल्याय योगं समाधिं युञ्ज्यात्, युञ्जीत अत्र युक्तं करोतु, योजयतु इति अर्थं भवति। अत्र तात्पर्यम् एवमस्ति। अत्र शुद्धे स्थाने अधोभागे तादृशम् आसनं भवेत् इत्येव। अत्र यत् न अत्युन्नतं नाति अतिनीचम्, अत्र योगी अत्र शुद्धस्थानं भवतु, तस्य ध्यानं करणीय स्थानः, यत् अत्र अत्युन्नतम् अपि उन्नतमपि न भवतु, नीचमपि न भवतु, मध्यस्तरे इत्येव। तस्मिंश्च आसने कुशान् उज्जिनम्, अत्र कुशान् अत्र दर्भाम्, अपि च कृष्णाजिनम् अत्र मृदुवस्त्र उपरि उपरि 1 by 1 इत्येव, मृदुवस्त्रञ्च क्रमेण प्रसार्य अत्र उपरि उपरि प्रसार्य, अनन्तरं क्रमेण अत्र तत्र सः उपविश्य, योगी उपविश्य अवधानेन मनः प्रभृतीनां सर्वेषाम् इन्द्रियाणां क्रियां नियन्त्रणं कृत्वा अत्र चित्तशुद्धये समाधिं कुर्यात् इत्येव भवति। अत्र सर्वम् अत्र जितेन्द्रियः भूत्वा इन्द्रियाणाम् अत्र नियन्त्रणं भूत्वा योगी ध्यानासक्तः भवेत् इत्येव अर्थं भवति। अत्र शुचौ इत्युक्ते शुद्धे इति भवति, विविक्ते स्वभावतः संस्कारतो वा देशे स्थाने इत्येव, प्रतिष्ठाप्य अत्र स्थिरम् इत्युक्ते अचलम् आत्मनः आसनम्, अत्र नात्युच्छ्रितं नातीव उच्छ्रितं न अपि अतिनीचम् इत्येव अर्थम्। अनन्तरं तच्च चैलाजिनकुशोत्तरं, चैलम् अजिनं कुशाश्च उत्तरे यस्मिन् इत्येव भवति, आसने तत् आसनं चैलाजिनकुशोत्तरम् इत्येव। अत्र पाठक्रमात् विपरीतः अत्र क्रमः भवति, अत्र चैलादीनाम् इत्येव। अनन्तरं प्रतिष्ठाप्य अनन्तरं किं भवति अत्र, अनन्तरं तत्र अस्मिन् आसने उपविश्य योगं युञ्जात्। कथम् इत्युक्ते अत्र सर्वविषयेभ्यः उपसंहृत्य एकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः, चित्तं च इन्द्रियाणि च चित्तेन्द्रियाणि तेषाम् इत्येव, क्रियाः संयता यस्य सः यतचित्तेन्द्रियक्रियः इत्येव। सा किमर्थं योगं युञ्जात् इति अत्र आत्मशुद्धये आत्मविशुद्धये अंतकरणस्य
विशुद्धार्थम् इत्येतद् भवति इत्येव। बाह्यमानसं मुक्तम् अधुना शरीरधारणं कथम् अत्र इत्युच्यते इति अग्रिमश्लोकमपि अत्र अनन्तरं पश्यामः। इदानीं श्लोकः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं चैलाजिनकुशोत्तरम्। अनुराधा भगिनी राम राम भगिनी शुचौ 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 शुशु शङ्करश शुचौ शुचौ देशे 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 प्रतिष्ठाप्य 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 स्थिरं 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 आसनम् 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 आत्मनः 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 न न अत्युच्छ्रितं न अत्युच्छ्रितं न अत्युच्छ्रितं न अतिनीचं न अतिनीचं न अतिनीचं चैलाजिनकुशोत्तरम्। चैलाजिनकुशोत्तरम् चैलाजिनकुशोत्तरम् शुचौ देशे प्रतिष्ठाप्य शुचौ देशे प्रतिष्ठाप्य शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः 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 नात्युच्छ्रितं नातिनीचं नात्युच्छ्रितन्नातिनीचं नात्युच्छ्रितन्नातिनीचं चैलाजिनकुशोत्तरम्। चैलाजिनकुशोत्तरम् चैलाजिनकुशोत्तरम् शुचौ देशे प्रतिष्ठाप्य शुचौ देशे प्रतिष्ठाप्य शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः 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 नात्युच्छ्रितन्नातिनीचं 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 चैलाजिनकुशोत्तरम्। चैलाजिनकुशोत्तरम् चैलाजिनकुशोत्तरम् शुचौ देशे प्रतिष्ठाप्य शुचौ देशे प्रतिष्ठाप्य शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः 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 नात्युच्छ्रितन्नातिनीचं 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 चैलाजिनकुशोत्तरम्। चैलाजिनकुशोत्तरम् चैलाजिनकुशोत्तरम् शुचौ शुचौ वदतु। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं चैलाजिनकुशोत्तरम् शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं चैलाजिनकुशोत्तरम् सम्यक्। आनन्दवल्ली भगिनी शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं चैलाजिनकुशोत्तरम् जीनमस्तु चैलाजिन चैलाजिनकुशोत्तरम् शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः
नात्युच्छ्रितन्नातिनीचं शैलाजिनकुशोत्तरम् अरुणोदय भगिनी राम राम शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं शैलाजिनकुशोत्तरम् शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं शैलाजिनकुशोत्तरम् कामकोटि भगिनी शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं शैलजिनकुशोत्तरम् शैलाजिन नास्ति शैलाजिन शैलाजिनकुशोत्तरम् शुचौ देशे अत्र सु नास्ति शु शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं शैलाजिनकुशोत्तरम् दुर्गा लक्ष्मी भगिनी शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं शैलाजिनकुशोत्तरम् शुचौ देशे प्रतिष्ठाय शु शुचौ देशे प्रतिष्ठाप्य स्थिरमानसमात्मनः मासन स्थिरम् आसन स्थिरं शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं शैलाजिनकुशोत्तरम् अग्रिमः श्लोकः तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये आह्वयतु कारयामि वा भगिनी उक्तवती पूर्वे पद्मरङ्गस्वामी भगिनी राम राम भगिनी तत्र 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 एकाग्रं एकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्य आसने युञ्ज्यात् योगं आत्मविशुद्धये तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः
यतचित्तेन्द्रियक्रियः यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् उपविश्यासने युञ्ज्यात् उपविश्यासने युञ्ज्यात् विश्या शकार विश्या उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये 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 तत्रैकाग्रं मनः कृत्वा तत्रैकाग्रं मनः कृत्वा तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः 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 उपविश्यासने युञ्ज्यात् उपविश्यासने युञ्ज्यात् उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये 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 तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये हरिता एल्लूरी भगिनी हरिता एल्लूरी भगिनी तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये एकवारं तत्रैकाग्रं मनः तत्रैकाग्रं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः यतचित्तेन्द्रियक्रियः अत्र द्वित्वं भवति यतचित्तेन्द्रियकृतः चित्तेन्द्रिय यतचित्तेन्द्रियकृतः क्रियः यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये हरिणीप्रिया शिवरामन् भगिनी तत्रैकाग्रं मनः गा नास्ति तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये यु ञकार जकार यकार त युञ्ज्यात् ओके भगिनि तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये
हेमावती भगिनी तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियः यक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये के कविता भगिनी तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने शङ्करश उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् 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 योगमात्मविशुद्धये रेवती भगिनी तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् अनुस्वार अपि अस्ति अत्र युञ्ज्यात् योगमात्मविशुद्धये तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये अग्रिमश्लोकः तदपि द्वयमस्ति मिलित्वा समङ्काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् समङ्काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः अत्र समङ्ग अनुस्वारानन्तरं ककार अस्ति परसवर्ण भवति धा महाप्राणं स्थि महाप्राणम् अस्ति अन्यथा अस्ति एतश्च दिशश्च भवति सम्प्रेक्ष्य क्ष अपि च यकार क्ष्य अनन्तरं विगतभिः महाप्राणम् अत्र मनस् विसर्गस्य सकार अपि च अनुस्वारस्य यकार परसवर्णः इदानीं पदच्छेदः एवमस्ति समं काय शिरोग्रीवं समस्तपदं धारयन् अचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशः च अनवलोकयन् इत्येव भवति अनन्तरं प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः युक्तः आसीत मत्परः इत्येव अस्ति अत्र
मिलित्वमेव अन्वयः अस्ति अत्र। अत्र कायशिरोग्रीवं समम् अचलं धारयन् स्थिरः भूत्वा स्वं नासिकाग्रं सम्प्रेक्ष्य दिशः च अनवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः सन् मनः संयम्य मच्चित्तः मत्परः युक्तः आसीत् इत्येव भवति। अनन्तरं पदार्थम् एवमस्ति अत्र कायशिरोग्रीवम् इत्युक्ते अत्र कटिशीर्षाकण्ठम् इति भवति। अत्र उल्टा इति मन्ये कटिशीर्षाकण्ठं कण्ठे अत्र स्थिता इति भवति। कटिशीर्षाकण्ठं समम् अवक्रम् इति भवति। अचलम् अकम्पं धारयन् धरन् स्थिरः भूत्वा स्वं स्वकीयं नासिकाग्रं नासिकायाः अग्रभागम् अत्र नासिकाग्रं नासिकास्य अग्रभागम् इति सम्प्रेक्ष्य अवलोक्य अत्र एतद् एवं दृष्ट्या अवलोक्य दिशः च अनवलोकयन् अपश्यन् प्रशान्तात्मा शान्तचित्तः विगतभिः अपगतभयः। अनन्तरं ब्रह्मचारिव्रते ब्रह्मचर्ये इति स्थितः वर्तमानः मनः चित्तं संयम्य नियन्त्र्य मच्चित्तः मन्मनस्कः मत्परः आत्मपरायणः युक्तः समाहितः आसीत् उपविशेत् इति भवति। अत्र योगी कथं भवेत् इत्येव अत्र एवमेव योगी भवेत् इति अत्र अस्ति। अत्र कटिं स्थिरं तात्पर्यम् अत्र एवम् अस्ति। अत्र कटिं शिरः ग्रीवाञ्च समं धारयन् निश्चलम् उपविशेत् इत्येव। अनन्तरं दिशः अनवलोकयन् दृष्टिं नासिकाग्रे संस्थापयेत् इत्येव। एकाग्रचित्तः इत्येव। प्रशान्तात्मा भयरहितः ब्रह्मचर्ये स्थितः मनः नियन्त्र्य मयि एव दत्तचित्तः समाहितः सन् उपविशेत् इत्येव अत्र तात्पर्यमस्ति। इदानीम् अत्र समं कायशिरोग्रीवम् इत्युक्ते अत्र कायश्च शिरश्च ग्रीवा च कायशिरोग्रीवं तत् समं धारयन् इत्येव। अचलं च इत्येव। अनन्तरं समं धारयतः चलनं सम्भवति अतः विशिनष्टि अचलमिति इत्येव। स्थिरः भूत्वा इति अर्थः। स्वं नासिकाग्रम् अत्र सम्प्रेक्ष्य सम्यक् प्रेक्षणं दर्शनं कृत्वा एव इति इव शब्दः लुप्तः अत्र द्रष्टव्यम् अस्ति। अनन्तरं न हि स्वनासिकाग्र सम्प्रेक्षणमिह विदित्सितम् इति। अत्र किं तर्हि इत्युक्ते अत्र चक्षुषः दृष्टिं सन्निपातः स च अन्तःकरणसमाधानापेक्षः विवक्षितः। अत्र स्वनासिकाग्र सम्प्रेक्षणमेव चेत् विवक्षितं। मनः तत्रैव समाधियेत आत्मनि इत्येव। आत्मनि हि मनसः समाधानं वक्ष्यति इति अत्र अन्यत् अपि अस्ति। अत्र तस्मात् इव शब्दलोपेन अक्ष्णो दृष्टि सन्निपात एव सम्प्रेक्ष्य इति उच्यते। दिशश्च अनवलोकयन् दिशाञ्च अवलोकनम् अन्तराकुर्वन् इत्येतत् तत्र। अनन्तरं प्रशान्तात्मा अत्र प्रशान्तात्मा इत्युक्ते तत्र प्रकर्षेण शान्तः आत्मा अन्तःकरणं यस्य सः अयम् अत्र प्रशान्तात्मा अत्र इत्येव। अनन्तरं विगतः भयः अत्र ब्रह्मचारिव्रते स्थितः ब्रह्मचारिणः व्रतं ब्रह्मचर्यम् इत्येव भवति। गुरुशुश्रूषा भिक्षान्न भुक्तादि तस्मिन् स्थितः तद् ब्रह्मचारी सर्वं भवति किल तदेव रीत्या तदनुष्ठाता भवेत् इति अर्थः। किञ्च मनः संयम्य अत्र मनसः वृत्तिः उपसंहृत्य इत्येतत् तत्र अर्थं भवति। अत्र मच्चित्तः मयि परमेश्वरे तस्य चित्तं परमेश्वरे स्थितः भूत्वा
यस्य सहायं मच्चित्तः इत्येव युक्तः सः योगी समाहितः सन् आसीत उपविशेत् इत्येव मत्परः अहं परः यस्य सहायं मत्परः भवति इत्येव कश्चित् तत्र रागी स्त्री चित्तः न तु स्त्रीमेव परत्वेन गृह्णाति इति किं तर्हि अत्र राजानं अत्र महादेवं वा अयं तु मच्चित्तः मत्परश्चः इत्येव अतः इदानीं योगफलम् उच्यते इत्येव अग्रिमश्लोकं भवति। इदानीं श्लोकः समङ्काय शिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। विजया सुब्रह्मण्यन भगिनी। राम राम। समं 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 कायशिरोग्रीवं कायशिरोग्रीवं धारयन् धारयन् अचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशः च अनवलोकयन् समङ्काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् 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 वेंकटेश्वरन महोदय। समङ्काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्
समङ्काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। उषासुन्दरं भगिनी। समङ्गाय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। समङ्गाय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। उमा मुरली भगिनी। समङ्काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। समङ्काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। वृंदा भगिनी। Yes. समङ्काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। पुनरेकवारं वदतु भगिनी। समङ्काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। अग्रिमश्लोकः। प्रशान्तात्मा विगतभीः ब्रह्मचारिव्रते स्थितः मनः संयम्य युक्त आसीत मत्परः। राजेश्वरी के भगिनी। राम राम। प्रशान्तात्मा प्रशान्तात्मा विगतभीः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः युक्तः आसीत मत्परः। प्रशान्तात्मा विगतभीः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीत मत्परः। प्रशान्तात्मा विगतभीः ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तः युक्त आसीत मत्परः। प्रशान्तात्मा विगतभीः ब्रह्मचारिव्रते स्थितः
ब्रह्मचारिव्रते स्थितः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः मनः संयम्यमच्चित्तः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः युक्त आसीत मत्परः युक्त आसीत मत्परः प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः उमा पाटील भगिनी आं भगिनि प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः राखी सनोज भगिनी प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः शिवामुत्तुस्वामी महोदय प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तः युक्त आसीत मत्परः अभवत् भगिनी समपयामः अस्तु योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं चैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये समं कायशिरो ग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः
मनः संयम्य मच्चित्तः युक्त आसीत मत्परः यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी लोकोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण मयि महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु। धन्यवादाः सर्वेभ्यः।